हरि बोला हरि हरि बोला हरि हरि बोला योगिनश्चैव पश्यन्तात्मानवस्थितौ चक्रो प्राकृतात्मानो नैव पश्यन्ति चेतसः गदादित्वं गतं तेजो जगदभासयतेऽखिलो यच्छन्दामसि यच्चाग्रो तत्तेजो विद्धिमामगौ कामाविश्वच भूतानि धारयादहमोजसा कृष्णामीचौषधिः सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्ता पचमन्यं चतुर्विधौ सर्वश्च चाहं हृदि सन्निविष्टो मतस्पतिज्ञानपपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृतवेदविदेव चाहो द्वावैवो पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कुतस्तोऽक्षर उच्यते।